नमस्कारः। आरो सूर्य श्रोतॄणां स्वागतमस्ति। अद्य श्रीमद् अरविन्दविरचित धीमदर् इति तस्य संस्कृतपार्श्वे पश्यन्तः स्मः। तर्हि तृतीयविभागः अद्य आगामी तत्र कक्षायामपि भविष्यति। तत्र किमस्ति इत्युक्ते अद्य तु किम् इति अपेक्षणीयं, श्रीमातरं वयं किं पृच्छामः इति अपि अत्र अस्मान् सूचयति। जीवनपथे सकलभयविपत्तिसङ्कटेभ्यः सुरक्षार्थं कवच आवृतवत् विचरणाय नित्यसहचरे द्वे ते एव अपेक्षिते। तत्र सुरक्षणार्थं द्वयमेव आवश्यकम् इति वदति। प्रथमं तावत् मातुः भगवत्याः कृपा। मातुः कृपा प्रथमम् अस्माभिः तत्र प्रष्टव्या अथवा ज्ञातव्या। द्वितीयञ्च श्रद्धा, सत्यता, समर्पणमयी युष्मदन्तस्थितिः। अस्माकम् अन्तः समर्पणं तत् कथं भवेत्? तत्र समर्पणमपि श्रद्धया, तस्मिन् श्रद्धा सत्यता एतत् द्वयमपि भवेत्। एतयोः युक्ता समर्पणमयी भवेत्। शुद्धा, सरला, निर्दोषा च भवतु वः श्रद्धा। तत्र पुनः श्रद्धा कीदृशी भवेत् इत्युक्ते शुद्धा भवेत्, सरला भवेत्, निर्दोषा च भवेत्। इत्युक्ते वयं यस्यां वयं तत्र श्रद्धां दर्शयामः, मातुः कृपा भवतु इति यदि वयं श्रद्धां दर्शयामः, सा श्रद्धा अत्यन्त शुद्धा भवेत्, सरला भवेत्, निर्दोषा भवेत्। तत्र अस्माकं श्रद्धायां किमपि तत्र अशुद्धता वा काठिन्यं वा तत्र दोषं वा न भवेत्। अनन्तरमस्ति मनोमय प्राणमय पुरुषयोः अहं मयि श्रद्धा खलु महत्व आकाङ्क्षया कलुषिता। गर्व मिथ्या अभिमान मानसिक मद प्राणिकस्य एतदपि भवति। तत्र स्वैरता, प्राणिकस्वैरता, वैयक्तिक अभियाचनाभिः अपरा प्रकृतेः तुच्छ तुष्टीनां कामनाभिः च अभिदूषिता। इत्युक्ते अत्र वयं पूर्वं श्रद्धा इत्यत्र निर्दोषा इति उक्तवन्तः। निर्दोषा इत्युक्ते श्रद्धा कीदृशी भवेत् इति अस्मिन् तत्र द्वितीये तत्र वाक्ये सूचयन्तः सन्ति। तत्र श्रद्धा कीदृशी भवेत् इत्युक्ते तत्र अहङ्कारः न भवेत्। अहं कुर्वन्नस्मि, अहं कुर्वती अस्मि इति अहं मयि इति न भवेत्। अपि च वैयक्तिक अभियाचनाः इत्युक्ते वैयक्तिक अस्माकं डिसैर्स् किमपि अस्माकं तत्र अपेक्षाः तत्र तादृशमेव न भवेत्। एतत् सर्वमपि अपरा प्रकृतेः प्रभावेन एतत् सर्वमपि भवति। ओके, तत्सर्वं च एतत् सर्वं तुच्छं निम्नम् एतत् सर्वम्। अतः एतादृशं न भवेत् इति। ईदृशी श्रद्धा तु निम्ना धूमाच्छन्ना अग्निशिखा। यदि अस्माकं श्रद्धायाम् एतादृशम् अस्ति चेत् एतत् तत्र
आच्छाद्य धूप आच्छन्ना अग्निशिखा दीपः अस्ति तत्र अग्निः ज्वलति किन्तु तस्य उपरि धूमस्य आच्छन्नता कारणात् तत्सर्वमपि तत्र मलिनमेव दृश्यते किमपि धूपस्य प्रकाशः एव न दृश्यते तथा भवति अतः एतादृश अश्रद्धाया तत्र दोषाः अस्माकं तत्र अभीप्सायां न भवेयुः अस्माकं समर्पणे न भवेत् न हि सा ऊर्ध्वं स्वर्गं प्रति प्रोज्वलितुं समर्था यदि एतादृशमस्ति तर्हि श्रद्धा वा तत्र अस्माकं समर्पणं वा एतादृशमस्ति चेत् एतत् स्वर्गं प्रति इत्युक्ते उन्नतं प्रति औन्नत्यं प्रति तत्र प्रोज्वलनम् अस्माकं पुरोगमनं न भवति स्वजीवनं भगवत्कार्यार्थं भगवद् अभिव्यक्तौ साह्यप्रदानार्थं चैव प्राप्तम् अवबोधत केवलं भगवतः कृते इति एव कार्यं भवेत् मा काङ्क्षत किमपि अन्यत् किमपि न अपेक्षां करोतु काङ्क्षत केवलं भगवच्चेतनायाः पावित्र्यं शक्तिं ज्योतिः वैशाल्यं निश्चलशान्तिम् आनन्दं च युष्माकं देहप्राणमनसां रूपान्तरं पूर्णत्वं च साधयितुं तस्याः साग्रह तत्र प्रयासञ्च पश्यन्तु अत्र किं न भवेत् इति उक्तवन्तः अनन्तरं किं भवेत् तत्र कीदृशम् अपेक्षणीयं कीदृशी प्रार्थना करणीया इत्यपि अत्र वदन्ति तत्र यदि तस्याः मातुः शक्तिः तत्र ज्योतिः वैशाल्यम् इत्यादिकम् आवश्यकम् इति चिन्तनीयं किमर्थम् अपि च अस्माकम् एतत् सर्वमपि रूपान्तरं पूर्णत्वं च साधयितुं भवती आगत्य करोतु इति वयं तदेव अस्माकं तत्र अपेक्षा भवेत् न प्रार्थ्यं किञ्चित् अन्यत् प्रार्थ्यं केवलं दिव्यम् आध्यात्मिकं विज्ञानमयं च सत्यं तस्य चरितार्थता च भूतले निज आत्मनि तेषु च सर्वेषु ये भगवता आहूता वृताः च प्रार्थ्याः च ताः परिस्थितयोः याः सत्यस्य सृष्टये समस्त विरोधिशक्तिषु तस्य विजयार्थं च अपेक्षिताः केवलं दिव्यम् आध्यात्मिकं विज्ञानमयं सत्यम् एतदेव अस्माभिः प्रार्थनीयं प्रार्थ्यम् अस्माभिः प्रष्टव्यं प्रार्थना करणीयाः विषयाः एते तत्र अतः तत् प्रार्थ्याश्च ताः परिस्थितयः याः सत्यस्य सृष्टये सत्यसृष्टिनिमित्तं यादृशी परिस्थितिः यादृश्यः परिस्थितयः भवेत् तादृशमेव भवेत् अन्यत् सर्वमपि तस्य विरुद्धं सर्वमपि निर्गच्छेत् इति अस्माभिः प्रार्थनीया तत्र अन्यत् सर्वं तस्य विघ्नं ये कुर्वन्ति तस्य सर्वस्यापि तत्र विजयार्थं च अपेक्षितः तेषां पराजयं भवतु अस्माकं तत्र रूपान्तरणाय अपेक्षितं सर्वमपि विजयं प्राप्नोतु इति अस्माभिः प्रार्थनीयं भगवन्तम् उद्दिश्य अस्माकं प्रार्थना एवं भवेत् इति स्पष्टम् अत्र उक्तवन्तः सर्वे कृपया एतत् अवगच्छन्तु आचरन्तु अवगच्छामः आचरामः जयतु जयतु संस्कृतं जयतु जयतु भारत।